शेषवेजायुधे च नमः स्वायुधाय च सधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूत्याय च सरस्याय च नमो नाट्याय च वैद्याय च नमः गोप्याय च भट्याय च वैवश्याय च वश्याय च नमो मेघ्याय च विद्युत्याय च नमो इंद्रियाय च दभ्याय च नमो गोप्याय च श्रियाय च वास्तवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च शंगाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रेवताय च दूरेवताय च नमो खनिजने च नमो वृक्षेभ्यो अरिगेसेभ्यो नमस्काराय नमो नमः शंकराय च मयस्कराय च नमः शिवाय च शिवधराय च नमः कीर्त्याय च भार्याय च भार्याय च नमः प्रदरणाय च उत्तरणाय च नमः आकाशाय च लाभ्याय च नमः सस्याय च वेद्याय च